श्रीगुरुभ्यो नमः हरिः ओम् अथ श्रीमन्नारायणीयं चतुर्विंशतितमं दशकं प्रह्लादचरितवर्णनम् हिरण्याक्षे पुत्रिप्रवरवपुषा देवभवता भवता हते शोक

धातारङ्घोरं सकलु खलु तपसित्वा न चिरतः पुरः साक्षात्कुर्वन् सुरनरमृगात्यैरनिधनं वरं लब्ध्वा तृप्तो जगदिकभवन्नायकमिदं परिक्षुन्दन्निन्द्रा ततः त्वामगणयन् त्वां भूय तव पतमवाप्तस्य चरिपोः बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषाः न तन्नुच्चैस्तत्राप्यखिलभुवनान्ते च मृगयन् मत्वा स खलु निववृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ ीणापाणेरधिगतभवद्भक्तिमहिमा स वै जात्या दैत्यशिचुरपि समेत्य त्वयिरतिं गतस्त्वद्भक्ताना वरद परमोदाकरणताम् सुरारीणां हास्यन्तव चरणदास्यन्ति निज स दृष्ट्वा दुष्टात्मा गुरुशिशिक्षिरममुम् गुरुप्रोक्तं चासादमभद्राय दृढमित्यपाकुर्वन् सर्वम् तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठम् किमिति परिपृष्टेथ वर्या पर्या वर्यामभिगतति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वथोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्ध सुबहुमथितो दिग्गजगणैः महासर्वैर्दष्टोऽप्यनशनगराहारविधुतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नयि विभो त्वयि नस्तात्मत्वात् किमपि न निपीडामभजत ततः शङ्काविष्टः स पुनरधिदुष्टोऽस्य जनकः त्या तद्गे किल वरुणपाशैस्तमरुणत् गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वम् परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलन्त्वत्स्तुतिपरं रुशान्तः प्राहैनम् कुलहतकहस्ते बलमिति बलं मे वैकुण्डस्तव च जगतां चापि सबलं स एवत्रैलोक्यं सकलमिति धीरोऽयमगधीत् हरे क्वासौ क्वासौ सकलजगदात्मा हरिति प्रफिन्दे करबालो दितिसुतः अतः पश्चाद्विष्णो न हि पति तुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम् इति श्रीमन्नारायणीये प्रह्लादचरितवर्णनन्नाम चतुर्विंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भ